दशकं 89 वृगासुरवधः फस्ट् श्लोकं सान्द्रा सेकेण्ड् मोक्षाब्दि थर्ड कल्यतां 4, 5, 6 सान्द्रा 7 योगमायै 8 मोक्षाब्दि 9 मोक्षाब्दि 10 सान्द्रा। रमा जाने जाने यदिह तव भक्तेषु विभवो रमा जाने जाने यदिह तव भक्तेषु विभवो न सद्यः सम्पद्यः तदिह मत कृत्वा दशमिनां न सद्यः सम्पद्यः तदिह मत कृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तिं कृत्वैव प्रतिशत्सि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीयेत् च्युतिकथा प्रशान्तेषु क्षिप्रं न खलु भवदीयेत् च्युतिकथा। रमा जाने जाने यदिह तव भक्तेषु विभवो न सद्यः सम्पद्यः तदिह मत कृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीये च्युतिकथा। सत्यप्रसादरुषितान् विधिशङ्करादीन् सत्यः प्रसादरुषितान् विधिशङ्करादीन् केचित् विभो निजगुणानुगुणं भजन्तः केचित् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या स्पष्टं मृगासुर उदाहरणं किलास्मिन् स्पष्टं मृगासुर उदाहरणं किलास्मिन्। सद्यः प्रसादरुषितान् विधिशङ्करादीन् केचित् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या स्पष्टं मृगासुर उदाहरणं किलास्मिन्। शकुनिजः स तु नारदमेकदा शकुनिजः स तु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरं त्वरिततोषमपृच्छदधीश्वरं स च दिदेश गिरीशमुपासितुं स च दिदेश गिरीशमुपासितुं न तु भवन्तमभन्तुमसाधुषु न तु भवन्तमभन्तुमसाधुषु। शकुनिजः स तु नारदमेकदा त्वरितदोषमपृच्छदधीश्वरं स च दिदेश गिरीशमुपासितुं न तु भवन्तमभन्तुमसाधुषु। तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने शिरश्चित्वा सत्यः पुरहरमुपस्थाप्य पुरतः शिरश्चित्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनम् अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथाद्वव्रे भवति विमुखानां क्व शुभदीः जगन्नाथाद्वौरे भवति विमुखानां क्व शुभदीः। तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने शिरश्चित्वा सत्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथाद्वौरे भवति विमुखानां क्व शुभदीः। मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोदरुद्रं मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोदरुद्रं दैत्याद्भीत्या स्म देवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः दैत्याद्भीत्या स्म देवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः। तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तम् उद्वीक्ष्य सर्वं तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तम् उद्वीक्ष्य सर्वं दूरादेवाग्रतस्त्वं पटुवटुवपुषा तस्तिषे दानवाय
दूरादेवाग्रतस्त्वं पटुवटुवपुषा तस्तिषे दानवाय मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोदरुद्रं दैत्यात् भीत्या स्म देवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तम् उद्वीक्ष्य सर्वं दूरादेवाग्रतस्त्वं पटुवटुवपुषा तस्तिषे दानवाय भद्रं ते शागुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा भद्रं ते शागुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौलौ सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः शोभदच्छिन्नपातम् इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः शोभदच्छिन्नपातं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भद्रं ते शागुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीम् अङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः शोभतच्छिन्नपातं भ्रांशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् अधिकसत्त्वतां वेदितुं त्रिमूर्तिषु समादिशन् अधिकसत्त्वतां वेदितुम् अयं पुनरनादरात् उदितरुद्धरोषे विदौ अयं पुनरनादरात् उदितरुद्धरोषे विदौ हरेऽपि च जिहिंसिषौ गिरिजयाधृते त्वामगात् हरेऽपि च जिहिंसिषौ गिरिजयाधृते त्वामगात् भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् अधिकसत्त्वतां वेदितुम् अयं पुनरनादरात् उदितरुद्धरोषे विदौ हरेऽपि च जिहिंसिषौ गिरिजयाधृते त्वामगात् सुप्तं रमाङ्गभुवि पङ्कजलोचनं त्वां सुप्तं रमाङ्गभुवि पङ्कजलोचनं त्वां विप्रे विनग्नति पदेन मुदोक्तितस्त्वं विप्रे विनोग्नति पदेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः त्वत्पादचिह्नमिह भूषणमित्यवादीः सुप्तं रमाङ्गभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पदेन मुदोक्तितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः निश्चित्यते च सुदृढं त्वयि बद्धभावाः निश्चित्यते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षं सारस्वता मुनिवरा दधिरे विमोक्षं त्वामेवमच्युत पुनच्युतिदोषहीनं त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोच्चयैकतनुमेव वयं भजामः सत्त्वोच्चयैकतनुमेव वयं भजामः निश्चित्यते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षं त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोच्चयैकतनुमेव वयं भजामः जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित् परमरस निर्द्वैतवपुषं स्तुतं विष्णो सच्चित्
परमरसनिर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापश्रान्त्यै पवनपुरवासिन् परिभजे परितापश्रान्त्यै पवनपुरवासिन् परिभजे जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित् परमरसनिर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापश्रान्त्यै पवनपुरवासिन् परिभजे. श्रीहरये नमः.